ॐ नमो भगवते वासुदेवाय। ॐ नमो नारायणाय। श्रीमन्नारायणीयं दशकं 23 श्लोका 3। षष्ट्या ततः द्रुहितृभिः षष्ट्या ततो द्रुहितृभिः सृजतः कुल औघान् षष्ट्या ततो द्रुहितृभिः सृजतः कुलौघान् षष्ट्या ततो द्रुहितृभिः सृजतः कुलौघान्। दौहित्रसूनुः अथ तस्य दौहित्रसूनुरथ स विश्वरूपः दौहित्रसूनुरथतस्य स विश्वरूपः। षष्ट्या ततो द्रुहितृभिः सृजतः कुलौघान् दौहित्रसूनुरथतस्य स विश्वरूपः। षष्ट्या ततो द्रुहितृभिः सृजतः कुलौघान् दौहित्रसूनुरथतस्य स विश्वरूपः। त्वत्स्तोत्रवर्मितम् अजापयत् इन्द्रम् आजौ त्वत्स्तोत्रवर्मितमजापयदिन्द्रमाजौ। देव त्वदीयमहिमा खलु सर्वजैत्रः देव त्वदीयमहिमा खलु सर्वजैत्रः। त्वत्स्तोत्रवर्मितमजापयदिन्द्रमाजौ देव त्वदीयमहिमा खलु सर्वजैत्रः। त्वत्स्तोत्रवर्मितमजापयदिन्द्रमाजौ देव त्वदीयमहिमा खलु सर्वजैत्रः। षष्ट्या ततो द्रुहितृभिः सृजतः कुलौघान् दौहित्रसूनुरथतस्य स विश्वरूपः। त्वत्स्तोत्रवर्मितमजापयदिन्द्रमाजौ देव त्वदीयमहिमा खलु सर्वजैत्रः। षष्ट्या ततो द्रुहितृभिः सृजतः कुलौघान् दौहित्रसूनुरथतस्य स विश्वरूपः। त्वत्स्तोत्रवर्मितमजापयदिन्द्रमाजौ देव त्वदीयमहिमा खलु सर्वजैत्रः। षष्ट्या ततो द्रुहितृभिः सृजतः कुलौघान् दौहित्रसूनुरथतस्य स विश्वरूपः। त्वत्स्तोत्रवर्मितमजापयदिन्द्रमाजौ देव त्वदीयमहिमा खलु सर्वजैत्रः। षष्ट्या ततो द्रुहितृभिः सृजतः कुलौघान् दौहित्रसूनुरथतस्य स विश्वरूपः। त्वत्स्तोत्रवर्मितमजापयदिन्द्रमाजौ देव त्वदीयमहिमा खलु सर्वजैत्रः।